स्वरूपं तथा वाकलत्रं यशश्चारुचित्रं धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 तदकिम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतादिजातम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 तदकिम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 तदकिम् विदेशेषु मान्यो स्वदेशेषु धन्यो सदाचारवृत्तेषु मत्तो न चान्यो मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 तदकिम् क्षमामण्डले भूपभूपालवृन्दै सदा सेवितं यस्य पादारविन्दम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 तदकिम् यशो मे गतं भिक्षुदानप्रताप जगद्वस्तु सर्वं करेयः प्रसादात् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 तदकिम् न भोगेन योगेन वा वाजिराजो न कान्तामुखेनैन वित्तेषु चित्तम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 तदकिम् अरण्येन वासस्य गेहेन कार्ये न देहे मनोवर्तते मे त्वरज्ञे मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 तदकिम् गुरोरष्टकं यः पठेत् पुण्यदेहे यतिर्भूपतिर्ब्रह्मचारी च देहे लभेत् वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरोरष्टकं यः पठेत् पुण्यदेहे यतिर्भूपतिर्ब्रह्मचारी च देहे लभेत् वाञ्छितार्थं पदं ब्रह्मयज्ञं गुरोरुक्तवाक्येन मनो यस्य लग्नम् शरीरं स्वरूपं तथा वाकलत्रं यशश्चारुचित्रं धनं मेरुतुल्यम् मनश्चेन लग्नं गुरु